हरि ॐ श्रीगुरुभ्यो नमः ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं पञ्चदशं दशकम् कपिलोपदेशः मतिरिकगुणसत्ता पन्थकृत्तेष्व सत्ता त्वमृतकृतुपरुन्धे भक्तियोगस्तु सत्यं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं प्रकृति मगधकं का राष्ट्रमात्रा राष्ट्रभूतान् यापिकृता पिताजा कृप पुरुषाः पञ्चाभिमश्राप इति विधिता विपागो मुच्यते सौ प्रकृत्या कपिलतानुरित्त्वं देवहृत्य न्यागादिहि प्रकृतिगतगुणौ खैर्नज्यते पूरुषोऽयं यदि तु सचति तस्यां तद्गुणास्तं भजेरन् साप्यपेयात। तत्त्वालोचनैस्ताप्यपेयात् कपिलतनुरि त्वं देवभूत्यैन्यगादीः विबलमतिरुपात्तैरासनात्यैर्मदङ्गम् गरुडसमधिरूढं दिव्यभूषायुधालिततमालं रुचितुलिततमालं। तानुवेलम् कपिलतनुदि त्वन् देवबुद्धैन्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मैसुरसरितोघप्रत्यचित्तानुवृत्तिः भवति परमभक्तिस्साहि मृत्योर्विजेत्री कपिलतनुरुति त्वन् देवैन्यगादीः अहबहुल सा सञ्चितार्थैः कुटुम्बं प्रतिदिनमन्पुष्णन् श्रीजितो बाललाली विशतिः कुगृहशक्तो यातनं मय्य भक्तः कपिलतनुरिति त्वन्देवभूत्यैन्यगादीः युवतिजठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्यबाल्यं पुनरपि पदमुह्यस्त्येवतारुण्यकाले कपिलतनुरिति त्वं देवभूत्यैन्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्योपगामी मयि निहितमकामं कर्म तूदपदा पथार्थं कपिलतनुरुति त्वं इति सुविदितवेद्यान् देवहे देवहूतिम् कृतनुतिमनुगृह्य त्वङ्गतो योगिसङ्खैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ प्राहुदीच्या परम किमु बहुक्त्या त्वत्पदाम् भोज भक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढन् त्वं तद्विधूयाम यान्मे गुरुपवनपुरेश त्वय्युपाधत् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन् नमस्ते